श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 19 सर्गः। राघवेणाभये दत्ते सन्नतो रावणानुजः विभीषणो महाप्राज्ञः भूमिं समवलोकयन् खात् पपातावनीं हृष्टः भक्तैरनुचरैः सह स तु रामस्य धर्मात्मा निपपात विभीषणः पादयोः शरणान्वेषी चतुर्भिः सह राक्षसैः अब्रवीच्च तदा रामं वाक्यं तत्र विभीषणः धर्मयुक्तं च युक्तं च साम्प्रतं सम्प्रहर्षणम् अनुजो रावणस्याहं तेन चाप्यवमानितः भवन्तं सर्वभूतानां शरण्यं शरणागतः परित्यक्ता मया लङ्का मित्राणि च धनानि वै भवद्गतं मे राज्यं च जीवितं च सुखानि च तस्य तद्वचनं श्रुत्वा रामो वचनमब्रवीत् वचसा सान्त्वयित्वैनं लोचनाभ्यां पिबन्निव आख्याहि मम तत्त्वेन राक्षसानां बलाबलम् एवमुक्तस्तदा रक्षः रामेणाक्लिष्टकर्मणा रावणस्य बलं सर्वम् आख्यातुम् उपचक्रमे अवध्यः सर्वभूतानां गन्धर्वासुररक्षसां राजपुत्र दशग्रीवः वरदानात् स्वयंभुवः रावणानन्तरो भ्राता मम ज्येष्ठश्च वीर्यवान् कुम्भकर्णो महातेजाः शक्रप्रतिबलो युधि राम सेनापतिस्तस्य प्रहस्तो यदि वा श्रुतः कैलासे येन संग्रामे मणिभद्रः पराजितः बद्धगोधाङ्गुलित्राणस्त्ववध्यकवचो युधि धनुरादाय यस्तिष्ठन् अदृश्यो भवतीन्द्रजित् संग्रामसमयौ व्यूहे तर्पयित्वा हुताशनम् अन्तर्धानगतः शत्रून् इन्द्रजिद्धन्ति राघव महोदरमहापार्श्वौ राक्षसश्चाप्यकम्पनः अनीकस्थास्तु तस्यैते लोकपालसमायुधि दशकोटिसहस्राणि रक्षसां कामरूपिणां मांसशोणितभक्षाणां लङ्कापुरनिवासिनाम् स तैस्तु सहितो राजा लोकपालान् अयोधयत् सह देवैस्तु ते भग्नाः रावणेन महात्मना विभीषणवचः श्रुत्वा रामो दृढपराक्रमः अन्वीक्ष्य मनसा सर्वं
इदं वचनमब्रवीत्। यानि कर्मापदानानि रावणस्य विभीषण आख्यातानि च तत्त्वेन ह्यवगच्छामि तान्यहम्। अहं हत्वा दशग्रीवं सप्रहस्तं सबान्धवं राजानं त्वां करिष्यामि सत्यमेतद्ब्रवीमि ते। रसातलं वा प्रविशेत् पातालं वापि रावणः पितामहसकाशं वा न मे जीवन् विमोक्ष्यते। अहत्वा रावणं संख्ये सपुत्रबलबान्धवम् अयोध्यां न प्रवेक्ष्यामि त्रिभिः तैर्भ्रातृभिः शपे। श्रुत्वा तु वचनं तस्य रामस्याक्लिष्टकर्मणः शिरसा वन्द्य धर्मात्मा वक्तुमेवोपचक्रमे। राक्षसानां वधे साह्यं लङ्कायाश्च प्रदर्शनं करिष्यामि यथा प्राणं प्रवेक्ष्यामि च वाहिनीम्। इति ब्रुवाणं रामस्तु परिष्वज्य विभीषणम् अब्रवील्लक्ष्मणं प्रीतः समुद्राज्जलमानय। तेन चेमं महाप्राज्ञम् अभिषिञ्च विभीषणं राजानं रक्षसां क्षिप्रं प्रसन्ने मयि मानदा। एवमुक्तस्तु सौमित्रिः अभ्यषिञ्चद्विभीषणं मध्ये वानरमुख्यानां राजानं राजशासनात्। तं प्रसादं तु रामस्य दृष्ट्वा सद्यः प्लवङ्गमाः प्रचुक्रुषुः महात्मानं साधु साध्विति चाब्रुवन्। अब्रवीच्च हनूमांश्च सुग्रीवश्च विभीषणं कथं सागरमक्षोभ्यं तरामवरुणालयम्। सैन्यैः परिवृताः सर्वे वानराणां महौजसाम्। उपायं नाधिगच्छामः यथा नदनदीपतिं तराम तरसा सर्वे ससैन्या वरुणालयम्। एवमुक्तस्तु धर्मज्ञः प्रत्युवाच विभीषणः समुद्रं राघवो राजा शरणं गन्तुमर्हति। खानितः सगरेणायम् अप्रमेयो महोदधिः कर्तुमर्हति रामस्य ज्ञात्वा कार्यं महामतिः। एवं विभीषणेनोक्तः राक्षसेन विपश्चिता आजगामाथ सुग्रीवः यत्र रामः स लक्ष्मणः। ततश्चाख्यातुमारेभे विभीषणवचः शुभं सुग्रीवो विपुलग्रीवः सागरस्योपवेशनम्। प्रकृत्या धर्मशीलस्य राघवस्याप्यरोचत स लक्ष्मणं महातेजाः सुग्रीवं च हरीश्वरं सत्क्रियार्थं क्रियादक्षः
स्मितपूर्वमुवाचः। विभीषणस्य मन्त्रोऽयं मम लक्ष्मण रोचते, ब्रूहि त्वं सह सुग्रीवः तवापि यदि रोचते। सुग्रीवः पण्डितो नित्यं भवान् मन्त्रविचक्षणः, उभाभ्यां सम्प्रधार्यार्थं रोचते यत्तदुच्यताम्। एवमुक्तौ तु तौ वीरौ उभौ सुग्रीवलक्ष्मणौ, समुदाचारसंयुक्तम् इदं वचनमूचतुः। किमर्थं नौ नरव्याघ्र न रोचिष्यति राघव, विभीषणेन यच्चोक्तम् अस्मिन् काले सुखावहम्। अबध्वा सागरे सेतुम् घोरेऽस्मिन् वरुणालये, लङ्कानासादितुं शक्या सेन्द्रैरपि सुरासुरैः। विभीषणस्य शूरस्य यथार्थं क्रियतां वचः, अलं कालात्ययं कृत्वा समुद्रोऽयं नियुज्यताम्। यथा सैन्येन गच्छामः पुरीं रावणपालिताम्, एवमुक्तः कुशास्तीर्णे तीरे नदनदीपतेः, संविवेश तदा रामः वेद्यामिव हुताशनः। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 19 सर्गः।